युक्त्वा मैथिलीं राजा रावणश्चेत्रुरावणः सन्दिश्यति ततः सर्वा राक्षसीर्निर्जगामः निष्क्रान्ते राक्षसेन्द्रे तु पुनरन्तःपुरं गते राक्षस्यो भीमरूपास्ताः सीतां समभिदुद्रुवुः ततः सीतामुपागम्य राक्षस्य क्रोधमूर्छिताः परं परुषया वाचा वैदेहीमिदमब्रुवन् पौरस्त्यस्य वरिष्ठस्य रावणस्य महात्मनः दशग्रीवस्य भार्या त्वं सीतेन बहुमन्यसे ततस्तेकजटा नाम राक्षसी वाक्यमब्रवीत् आमन्त्र्य क्रोधतां राक्षी सीतां करतलोदरीं प्रजापतीनां षण्णां चतुर्धो यः प्रजापतिः मानसो ब्रह्मणः पुत्रः पुलस्त्य इति विश्रुतः पुलस्त्यस्य तेजस्वी महर्षिर्मानसस्तुतः नाम्ना स विश्रवा नाम प्रजापतिसमप्रभः तस्य पुत्रो विशालाक्षिरावणश्चेत्रुरावणः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि मयोक्तं चारु सर्वाङ्गि वाक्यं किन्नानुमन्यसे ततो हरिजटा नाम राक्षसी वाक्यमब्रवीत् विवर्त्य नयने कोपान् मार्जारसदृशे क्षणा येन देवास्त्रेस्त्रिंशद्देवराजश्च निर्जिताः तस्य त्वं राक्षसेन्द्रस्य भार्या भवितुमर्हसि ततस्तु प्रहसा नाम राक्षसी क्रोधमूर्छिता भर्त्सयन्ति तदा घोरमिदं वचनमब्रवीत् वीर्योत्सुक्तस्य शूरस्य सङ्ग्रामेष्वनिवर्तिनः बलिनो वीर्ययुक्तस्य भार्या त्वं किन्न लप्स्यसे प्रियां बहुमतां भार्यां त्यक्त्वा राजा महाबलः सर्वासां च महाभागां त्वामुपैष्यति रावणः समृद्धं स्त्रीसहस्रेण नानारत्नोपशोभितम् अन्तःपुरं समुत्सृज्य त्वामुपैष्यति रावणः अन्या तु विकटा नाम राक्षसी वाक्यमब्रवीत् असकृद्देवता युद्धे नागगन्धर्वदानवाः निद्रिताः समरे येन सते पार्श्वमुपागतः तस्य सर्वसमृद्धस्य रावणस्य महात्मनः किमद्य राक्षसेन्द्रस्य भार्या त्वं नेच्छसे अथ मे ततस्तु दुर्मुखी नाम राक्षसी वाक्यमब्रवीत् यस्य सूर्यो न तपति भीतो यस्य च मारुतः नवाति स्मायतापाङ्गे किं तस्य न तिष्ठसि पुष्पवृष्टिं च तरवो मुमुचर्यस्य वैभयात् शैलाश्च शुभ्रपानीयं जलदाश्चेदेच्छति तस्य नैऋतराजस्य राजराजस्य भामिनी किं त्वन्न पुरुषे बुद्धिं भार्यार्थे रावणस्य हि साधु ते तत्त्वतो देवि कथितं साधु भामिनी गृहाण सुस्मिते वाक्यमन्यथा न भविष्यसि इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे त्रयोविंशः सर्गः आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् जयत्यतिबलो रामो लक्ष्मणश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः दासोऽहं कौसलेन्द्रस्य रामस्याकृष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धे प्रतिबलं भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्पयित्वा पुरीं लङ्काम् अभिवाद्य मैथिलीं समुद्धार्थो गमिष्यामि मिषतां सर्वरक्षसाम् श्रीरामाय नमः।